मङ्गलाचरणं कुर्मः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्य अनघा गुणाः सेव्यतामक्षयो धीराः श्रिये चामृताय च। नमः परमात्मने। मान्यः, वयम् अमरकोशः इत्याख्यं कोशग्रन्थं पठन्तः स्मः। अस्य ग्रन्थस्य स्वर्गवर्गस्य अस्माकं क्रमे तत्र प्रथमकाण्डस्य स्वर्गवर्गस्य अस्माकं क्रमे तत्र द्वात्रिंशः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे वयं शम्भुनामसु कानिचन नामानि पठितवन्तः। तत्र त्रयस्त्रिंशं च पद्यमिदं पठितमासीत्, यत् कृशानुरेताः सर्वज्ञो धूर्जटिर्नीललोहितः हरस्मरहरो भर्गस्त्र्यम्बकस्त्रिपुरान्तकः इति। इदानीं शम्भुनामसु विद्यमानं ग्रन्थे अन्तिमं पद्यं क्रमानुसारं चतुस्त्रिंशञ्च पद्यं वयम् अद्य पठामः। एवञ्च त्रयस्त्रिंशस्य पाठस्य आरम्भः अस्माकं क्रमे जायते। हा, तत्र श्लोकः एवं भवति। मन्ये भवन्तः फलकं द्रष्टुं पारयन्ति इति। गङ्गाधरोऽन्धकरिपुः क्रतुध्वंसी वृषध्वजः व्योमकेशो भवो भीमः स्थाणु रुद्र उमापतिः इति। तर्हि गङ्गाधरः इत्यादयः तत्र ये शब्दाः सन्ति तेषां व्युत्पत्तिं विचारयन्तः व्याख्यातारं च पश्यन्तः अग्रे गच्छामः। गङ्गाधरः गङ्गाधरः अत्र अत्र अस्ति, पश्यन्तु। अत्र समासः एवम्। एकक्षणं लेखनीं स्वीकरोमि। स्थूललेखनीं स्वीकरोमि। हा, हा। गङ्गायाः धरः अत्र भवन्तः पश्यन्तः स्युः। षष्ठीसमासः, नाम षष्ठी तत्पुरुषसमासः कृतः दृश्यते। ततः अपि पूर्वम् अत्र धरः इति शब्दः साध्यते। तदर्थं कथयति धरति इति धरः इति पचाद्यच्, नाम धृङ् अथवा धृङ् इति धातुः, धृङ् धातु तस्य धृ इति अवशिष्यते। तस्मात् तत्र नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यनेन सूत्रेण तत्र अच् इति प्रत्ययः भवति। तर्हि धृ अ सार्वधातुकारधातुकयोः इत्यनेन सूत्रेण तत्र धातोः गुणः भवति धर अ धरा इति जायते। तर्हि गङ्गायाः धरः गङ्गाधरः इति भवति। उपपदसमासः वा महोदय? नैव, षष्ठी तत्पुरुषसमासः। उपपदसमासः अत्र न स्वीकर्तुं शक्यते। यदि उपपदसमासं कुर्मः अपि तर्हि रूपं गङ्गाधरः न भविष्यति, गङ्गाधारः इति भविष्यति। अण् अण् तत्र कर्मण्येण इत्यनेन अणि स्वीकृते एवं भवति। कौमुद्यां मूले अपि एषः विचारः कर्मण्यण् इत्यत्र विचार्यते। अतः गङ्गाधारः इति विवक्षा यदि, अथवा तादृशः प्रयोगः यदि, तर्हि तु गङ्गां धरति इति विग्रहः करणीयः। कर्म उपपदं तदा गङ्गा इति भविष्यति। तथा चेत् कुम्भं करोति इति कुम्भकारः इत्यादि, गङ्गाधारः धारः इति स्यात्। अतः गङ्गाधर इति दृष्ट्वा उपपदसमासः न वक्तव्यः, षष्ठी तत्पुरुषसमासः वक्तव्यः इति। धरा इति एवमेव उपयोक्तुं शक्यते तर्हि भाषायां। हा, स्वातन्त्र्येण गङ्गायाः धर स्वातन्त्र्येण अपि कर्तरि अच् अस्ति खलु, एषः पचाद्यच् इति। अस्तु एषः अस्तु। प्रायः प्रपचधातु पचादिगणः आकृतिगणः अस्ति।
प्रयोगानुसारं सर्वेपि धातवः अत्र भवितुमर्हन्ति। भवति इति भवः, पचति इति पचः, लिखति इति लेखः, क्रीडति इति क्रीडः, एवं अस्तु रीत्या अस्तु अस्तु ओके। कर्तृर्थ। एवं यः धरति सः धरः एव। अस्तु हा। ततः नामान्तरमस्ति अन्धकरिपुः। तत्र विग्रहं प्रदर्शयति। हा न न, गङ्गा इति शब्दः अग्रे आगमिष्यति, तथापि सामान्यतया वदामि, यथा वयं सर्वदा सामान्यतया शब्दानां व्युत्पत्तिं कथयामः, विशेषेण तु अग्रे वक्ष्यते एव। तत्र कल्पद्रुमं पश्यामः, तत्र अत्यन्तं रुचिकरी व्युत्पत्तिः उक्ता अस्ति, गमयति अर्थात् प्रापयति अथवा ज्ञापयति किं, भगवत्पदं या सा शक्तिः गङ्गा इत्युच्यते। अथवा गम्यते अर्थात् प्राप्यते अथवा ज्ञाप्यते मोक्षार्थिभिः या सा गङ्गा। अत्र गन्गम्यद्योः इति गम् धातोः गन् इति प्रत्ययः भवति। धातोः मकारस्य अनुस्वारः परसवर्णेन ङकारः, गन् एतस्य ग विशिष्यते गङ्गा, ततः टाप् भवति गङ्गा इति सिद्ध्यति। अग्रे आगच्छेत् मूले तदा द्रक्ष्यामः नदीनामसु। हा, अग्रिमः शब्दः भवति अन्धकरिपुः। तत्र अपि षष्ठी तत्पुरुषः एव। अन्धकस्य रिपुः अन्धकरिपुः इति। अन्धकः, अन्धकशब्दः अत्र दैत्यार्थे प्रयुक्तः वर्तते। तत्र वस्तुतः अस्य अन्येपि अर्थाः भवन्ति। अन्धकः एकः कश्चन मुनिविशेषः अपि श्रूयते। अ, तत्र अ, अपि च कश्चन नृपभेदः अपि अस्ति, देशभेदोऽपि वर्तते। अन्ध इति धातोः णुल् प्रत्यये सति अन्धक इति शब्दः वर्तते, सः दैत्यार्थे अपि भवति। अतः दैत्यः यः कोऽपि वर्तते तस्य रिपुः एषः भवति, शत्रुः एषः भवति। दैत्यस्य कदापि मित्रं न भवति शम्भुः। यद्यपि रावणसदृशाः उपासनया प्रसन्नं कुर्वन्ति शिवम् अपि, यतः शिवस्तु आशुतोषः अस्ति, झटिति प्रसन्नः भवति। किञ्चिदपि कोऽपि शत्रुः अपि यदि तस्य कृते भ्रमवशादपि तस्य नामोच्चारणम् अथवा किमपि आह्वानं करोति चेत् प्रसन्नः भवति। परन्तु तस्य कर्मफलव्यवस्थायां दुष्टः तु दुष्ट तत्र तस्य दुष्टफलमेव प्राप्स्यति। अतः दैत्यानां कृते वरदानं ददाति चेदपि तस्य रिपुः एव सः, शत्रुः एव सः, अतः अन्धकरिपुः। तत्र शत्रुपर्यायवाचकः रिपुशब्दः भवति। तत्र रप इति धातुः दृश्यते, औणादिके कुप्रत्यये रिपु इति सिद्ध्यति। तत्र अ, उणादिसूत्रेणैव रपधातोः रेफोत्तरवर्तिनः अकारस्य अकारादेशः इकारादेशः अपि क्रियते। तद् गच्छता कालेन अग्रे इतोपि वयं ससूत्रं स्पष्टतया पठिष्यामः। अग्रे क्रतुध्वंसी इति श्लोके अस्माभिः अग्रिमः शब्दः दृष्टः। तर्हि क्रतुध्वंसी इत्यत्र क्रतुध्वंसिन् इति नकारान्तशब्दः भवति। स्वामिन् शब्दस्य यथा रूपाणि पुंसि तद्वद् अस्यापि रूपाणि भवन्ति। अतः तत्र क्रतुध्वंसी, क्रतुध्वंसिनौ, क्रतुध्वंसिनः, हे क्रतुध्वंसिन्, एवं रूपाणि भवन्ति। तस्य व्युत्पत्तिरुच्यते। क्रतुं ध्वंसयति नाम, क्रतुः नाम यज्ञः, तस्य यज्ञस्य विनाशं कारयति इत्यर्थः। स्वगणान् प्रेषयित्वा। तर्हि कीदृशं तत्र अ, यज्ञं क्रतुं नाशयति सः इति चेत् तस्य यः श्वशुरः आसीत्, यः एतं विरुद्ध्य दुष्टानि वचनानि उक्तवान्, तादृशः दक्षः, अ, सती सत्याः पिता,
सत्याः पिता हा सत्यं तर्हि तस्य सा पौराणिकी काचित् कथा प्रसिद्धा अस्ति भवन्तः जानन्ति एव सर्वान् आहूतवान् परन्तु शिवं न आहूतवान् तर्हि तु क्षन्तव्य शिवपत्नी बहु खिन्ना सती तस्य यागे एव प्राणत्यागं कृतवती इति सर्वम् अस्ति अतः शिवः तु तर्हि बहु कुपितः अस्तु तस्य शिरश्छेदनादिकं सर्वं कृतवान् तस्य एतदपि यज्ञस्यापि ध्वंसं कृतवान् इति सर्वं पुराणेषु श्रूयते अतः तादृशः एषः क्रतुध्वंसी भवति क्रतुशब्दः यागार्थपरकः भवति तत्र कृधातोः क्रियः क्तुः इति उणादिसूत्रेण कृतशब्दः सिद्ध्यति यं वयम् अग्रे विस्तरेण पठिष्यामः ध्वंसधातुः विनाशाद्यर्थेषु भवति ध्वंसे ध्वंसः नाम नाशः तस्मात् णिच् प्रत्ययः यदि क्रियते तर्हि ध्वंसयति ध्वंसयतः ध्वंसयन्ति स्वयमपि सः नाशं कर्तुं शक्नोति परन्तु क्वचित् नाशाय सः तदेव शिरसः जटाम् उत्पाद्य ततः वीरभद्रम् उत्पाद्य प्रेषयति गच्छ यज्ञस्य नाशं कृत्वा याहि इति एवं रीत्यापि कथाः श्रूयन्ते अतः निजर्थस्यापि अत्र सङ्गतिः द्रष्टव्या ततः अत्र क्रतु अत्र उपपदसमासः अस्ति क्रतुम् इति कर्मण्युपपदे एकं सूत्रमस्ति सुप्यजातवर्णिनिस्ताच्छील्ये इति तच्छीलार्थे तस्य शीलं तच्छीलं तच्छीलस्य स्वभावः ताच्छील्यम् इति तर्हि तत्र आम् सुप्यजातवर्णिनिस्ताच्छील्येति णिनि प्रत्ययः क्रतु इति उपपदे भवति क्रतु ध्वंसी ध्वंसी अर्थात् णिच् सहितं धातुं वदन्नस्मि अहं ध्वंसी णिनि णिनि एतस्य इन् इति अवशिष्यते इकारः उच्चारणार्थकः कः नकारोत्तरवर्ती इकारः णकारस्य तु चुटु इत्यनेन इति संज्ञा भवति इन् इति अवशिष्यते ध्वंस इन् ध्वंसिन् क्षन्तव्य ध्वंसी इन् इति स्थिते णेरनिटि इत्यनेन णेरनिटि इत्यनेन सूत्रेण णेः लोपः भवति क्रतुध्वंस इन् क्रतुध्वंसिन् ततः विभक्तिकार्याणि कृत्वा क्रतुध्वंसी क्रतुध्वंसिनौ क्रतुध्वंसिनः एवं रूपाणि अत्र अवगन्तव्यानि समीचीनम् नमस्कारः महोदय। आं महोदय तत्र कथं जानीमः तत्र ताच्छील्ये एतत् सूत्रं कार्यं करोति इति? प्रयोगानुसारेण एव नाम सर्वेषु उपपदसमासेषु तत्र तु न भवति न न कुत्रचित्। तथा न तदेव णिनि प्रत्ययः यत्र तत्र एव अस्तु। नाम दुष्टानां यज्ञं नाशयितुम् अस्य स्वभावः अस्ति कस्य शिवस्य उत्तमान् ताच्छील्यस्य। यज्ञान् न नाशयति तद् यज्ञाः अपि द्विधा भवन्ति खलु तामसयज्ञाः अपि च सात्विकाः यज्ञाः इदानीं मादृशं यदि कोऽपि पृच्छेत् तर्हि केचन वैदिकाः अपि परन्तु अहं तान् वैदिकान् न मन्ये ते पशुयागं कुर्वन्ति सम्यक् पशुं कर्तयित्वा छागं कर्तयित्वा तस्य रक्तमांसादिभिः आहुतिदानं कुर्वन्ति तादृशस्य यागस्य नाशः अपेक्षितः इति मम मतिः यद्यपि सनातनपरम्परायां सः पाखण्डः प्रबलः अस्ति अधुनापि अस्ति कुत्रचित् किमुत अधिकं वदामि भगवत्पाद शङ्कराचार्यवर्यस्य परम्परायां बहवः वेदान्तिनः मीमांसकाश्च एतादृशान् पशुयागान् कुर्वन्ति कारयन्ति च ततः कथयन्ति वैदिकी हिंसा तु हिंसा न भवति इति नाम वेदे या उक्ता हिंसा सः पशुः साक्षात् स्वर्गं गच्छति यः कारयति यागं सोऽपि साक्षात् स्वर्गं गच्छति परन्तु एषः सर्वोऽपि पाखण्डः वेदविरुद्धम् आचरणं यत् पश्चात् कैश्चित् वाङ्मये मिश्रितं
हम्म? तस्य मिश्रणं कृतं स्वजिह्वायाः आस्वादवशात्। यतः तादृशयागेषु ते मध्ये किञ्चित् मांसं भुञ्जते अपि। तत्सर्वम् अहं जानामि, सप्रमाणं च वेद्मि, परन्तु अहं भगवतः आदिगुरोः आचार्यशङ्करस्य तु अहमपि उपासकः अस्मि। यतः तेन यदि वेदान्तस्य ब्रह्मसूत्राणां भाष्ये क्वचित् तथा प्रतिपादनं लेखनं कृतमपि अस्ति, तर्हि तत्र अस्माभिः अर्थान्तरैः समन्वयनं कर्तुं शक्यते, पर्याप्तः अवसरः अस्ति, निश्चयेन कर्तुं शक्यते। यतः पशुना स्वर्गकामः पशुना यजेत इत्यत्र पशुशब्दस्य बहवः अर्थाः भवन्ति। भवन्तः वैदिककोशं निघण्टु निरुक्तम् इत्यादिकं पश्यन्ति चेत् पशुशब्दः तत्र अग्न्यर्थे अपि अस्ति, पशुशब्दः तत्र वायोः अर्थे अपि अस्ति। परन्तु यैः स्व स्व सद्यः उत्पन्नस्य स्वसम्प्रदायस्य कुत्सितः आस्वादः अथवा कुत्सिता विचारधारा पोषणीया यदि तर्हि सः पशुशब्दस्य लौकिकमेव अर्थं तत्र स्वीकृत्य छागं गां तम् एतं सर्वं गृहीत्वा कर्तयित्वा पाखण्डं करिष्यति। एवं कोऽपि स्वर्गः न लभ्यते, कुत्रापि एवं मोक्षः वेदे नोक्तः वर्तते यत् पशोः हननं कृत्वा त्वं साक्षात् स्वर्गारोहणं करिष्यति, सः पशुः अपि त्वमपि। अतः तादृशानां दुष्टानां यागानां सः नाशकः अस्माकं शिवः भवति, उत्तमानां यागानां तु सः रक्षकः भवति। अस्तु, अग्रे आगच्छामः। वृषध्वजः इति तत्र एकं नाम श्रूयते। तत्र वृषः ध्वजः चिह्नम् अस्य इति उच्यते। बहुव्रीहि समासः एव अत्रापि वक्तुं शक्यते। अ, वृषः ध्वजशब्दः वाहनार्थे अपि दृश्यते अत्र कल्पद्रुम्। वृषः अर्थात् वृषभः, यं वयं तस्य परिवारे अथवा तस्य गणे तत्र नन्दिनं पश्यामः खलु, सः वृषः। वृषसेचने इति धातोः कप्रत्ययः भवति। तत्र पुरुषगौः यः भवति, hm, तस्य कृते एतद् उच्यते। तर्हि सः तस्य वाहनं, वृषः तस्य वाहनम् अस्ति। अत्यन्तं रुचिकरः वेषः अस्माकं शिवस्य अस्ति, पुराणोक्तशिवस्य। तर्हि वृषः तस्य ध्वजः अर्थात् वाहनं भवति। अत्र चिह्नम् इत्यपि अर्थः उक्तं वर्तते, उक्तः वर्तते। चिह्नं नाम हा, वृषः यदि भवति, यदि कुत्रचित् कैलासे वृषः चरन् अस्ति, तर्हि कोऽपि भक्तः यदि कैलासं प्राप्नोति, वृषं पश्यति, तर्हि वृषः तस्य तं चिह्नितं करोति, कं शिवम्। आम्, शिवः अपि अत्रैव अस्ति कुत्रचित् इति भावः। यद्यपि शिवः तु सर्वत्र अस्ति। अस्तु, परन्तु अद्यतनदुस्थितिः सा अस्ति यत् एषः वृषः देवालये एव सीमितः जातः। हिन्दुभिः न तु गौः पालनीयाः, न च वृषाः स्थापनीयाः। तर्हि अन्ततः ते कर्तनालयमेव प्राप्नुवन्ति, तत्र तेषां तथा हननं क्रियते। यदि वयं पश्यामः तर्हि आत्मा कम्पते, परन्तु तत्र नपुंसकता अस्माकं हिन्दूनामेव, अन्यत् किमपि न वदामि। न्यूनातिन्यूनम् एतावद्वा कर्तुं शक्नुमः। अस्तु, स्वयं स्वस्वजीवने वयम् अद्यतनकाले व्यस्ताः स्मः, परन्तु सम्भूय धनसङ्कलनं कृत्वा, यद्यपि तथा कार्याणि जायमानानि अपि सन्ति, परन्तु इतोपि उन्नतस्तरे धनसङ्कलनं कृत्वा गोशाला एका आरब्धा भवतु, तत्र कर्मचारिणः नियुक्ताः भवन्तु, वयं सर्वेपि तत्र पोषणं कुर्मः, दानं कुर्मः, येन गोवंशस्य रक्षा स्यात्। अस्तु, विषयान्तरं गच्छेत्, ततः पूर्वं वयम् अग्रिमं शब्दं प्रति गच्छामः। वृषध्वजः, ध्वज। महोदय, आं जी। ध्वंस इति अ, निजन्त विना अपि प्रयोगः अस्ति वा? तत्र ध्वंसधातुः प्रायः निजन्तः नास्ति खलु।
भवती दृष्टवती धातुपाठं? पश्यामि। ओके। ध्वंसति इति तु अहं कदापि न श्रुतवती। पश्यामः। ध्वंसयति इति एव भवति खलु। तर्हि पश्यामः, परिष्करणीयं यदि मया तथा। चुरादिगणस्य यदि एषः धातुः, न भ्वादौ दृश्यते खलु ध्वंसौ। अत्र किमुक्तं? सत्यम् अस्ति खलु, ध्वंसते, ध्वंसेते, ध्वंसन्ते। अन्यत्र तु न पश्यामि अहं ध्वंसधातुम् इत्येव स्मरणे आसीत् मम। पश्यामः, एकः एव धातुः दृश्यते भ्वादौ आत्मनेपदी अकर्मकः। सत्यं। तर्हि ध्वंसयति इति स्वीकरणीयं। तर्हि चुरादिगणे तु एषः धातुः नास्ति, अतः प्रेरणार्थकः णिच् करणीयः इति अहं चिन्तयामि महोदय। अस्तु। तथा। अस्तु। हा, ततः क्षणमेकं पुस्तकं दर्शय। हम्म, हम्म, भज धातोः अर्ष, तत्र अच् प्रत्ययं कृत्वा ध्वजशब्दः सिद्धः भवति। तद् अपि चिह्नार्थे अग्रे आगच्छति यदि विस्तरेण अग्रे पठेम। व्योमकेशः इत्यपि तस्य नाम अस्ति। तर्हि व्योम्नि केशाः यस्य इति। व्योम अर्थात् आकाशम्। हम्म, व्योमन् शब्दः अत्र भवति। तत्र नामन् सीमन् इति एकम् उणादिसूत्रमस्ति, तत्र निपात्यते एतत् एषः शब्दः। व्ये धातोः एवं साध्यते, तत्र निपातनवशात् साध्यते। व्योमन् इति नकारान्तः। कर्मन् इति शब्दः यथा तद्वदस्य रूपाणि भवन्ति। व्योम, व्योमनि, व्योमानि एवं रीत्या। अ, आ, तर्हि व्योम्नि सप्तमी विभक्तिः अस्ति। केशाः यस्य वर्तन्ते, नाम ताण्डवादिकं यदा सः करोति तर्हि तदा तस्य केशाः सर्वत्र विकीर्णाः भवन्ति। तर्हि सर्वत्र कुत्र सः आकाशः एव वर्तते। केशशब्दस्य च व्युत्पत्तिः तत्र के, क शब्दः मस्तकार्थे अपि अस्ति। के अर्थात् मस्तके शेते, शयनं करोति यः सः कः। केशाः सर्वदापि अस्माकं मस्तके एव शयनं कुर्वन्ति, अथवा शिरसि शयनं कुर्वन्ति। अस्माकं केशानाम् एकमेव कार्यमस्ति, सम्यक् शयनं करणीयम्। अतः पश्यन्तु कथं रुचिकरी व्युत्पत्तिः अस्ति खलु। के अर्थात् मस्तके, शेते यः सः केशः, शी क उपपदे सति शी धातु अच् प्रत्यये तत्र केशशब्दः साध्यते। के इत्यत्र सप्तम्याः अलुक् उच्यते। अलुक् समासः अपि अत्र अस्ति, अग्रे पठिष्यामः। अतः व्योम्नि केशाः। तर्हि व्योम नाम आकाशम्। आकाशं तु अनन्तम् अस्ति। कोऽपि अस्मिन् जगति वक्तुं न शक्नोति आकाशम् इतः आरब्धम् आकाशम् अत्र समाप्तं भवति। तर्हि तस्मिन् सर्वस्मिन् अपि आकाशे तस्य केशाः सन्ति। नाम एषः प्रयोगः एकप्रकारेण लाक्षणिकः। नाम तस्य सर्वव्यापकत्वस्य कथनम् अत्र कृतं वर्तते। पौराणिकप्रसङ्गानुसारम् अपि सङ्गतिः भवितुमर्हति, कोऽपि प्रसङ्गः स्यात् तत्र। परन्तु नाम सः तथा व्यापकः वर्तते यत् तस्य केशाः सर्वत्र विद्यमानः आकाशे वर्तन्ते। नाम अन्ततः भावः एषः, सः सर्वत्र अस्ति, एकस्मिन्नेव देशविशेषे सः नास्ति। सः विशेषेण क्वचित् एकत्र एव तिष्ठति इति नास्ति। सर्वत्रापि समानरूपेण नित्य, क्षन्तव्यं, नित्यः च सन् सः तिष्ठति। अतः व्योमकेशः। ततः भवः इति तस्य एकं नाम, तस्य व्युत्पत्तिरुच्यते। भवति यः सः भवः। अत्रापि पचाद्यचित्यनेन नन्दिगलिः पचाद्विलीनेन च इत्यनेन अचित्युच्यते। भवते यः सः, सोऽपि भवः भवति। भवते, भवेते, भवन्ते एवमपि रूपाणि भवन्ति, परन्तु तत्र अन्य भवति इत्यत्र तु भूसत्तायाम् इत्येव। भवते इत्यत्र भूप्राप्त्यर्थकः अपि एकः धातुः अस्ति। आत्मनेपदी सः धातुः भवति चुरादिषु। आत्मनेपदी सेट्, तत्र
णिच् विकल्पेन भवति भावयते इत्यपि भवति भवते इत्यपि भवति चुरादिषु बहवः धातवः तादृशाः सन्ति येभ्यः णिच् विकल्पेन भवति अतः यस्मिन् पक्षे णिच् न भवति तस्मिन् पक्षे भवते इति भवति अपि च णिचः विकल्पेन विधानं ज्ञापकसिद्धं भवति अतः सद्यः सूत्रं मा पृच्छन्तु महोदय चुरादिभ्यः णिच् विकल्पेन केन सूत्रेण भवति इति चेत् सूत्रं नास्ति किमपि ज्ञापकम् अस्ति गणस्य मध्ये तत् सद्यः न स्मरामि कदाचित् विषयः यदा उपस्थितः भविष्यति तदा द्रक्ष्यामः चुरादिषु प्रसिद्धः विषयः अस्ति अस्तु तर्हि महोदय अ, महोदय तत्र भूचुरादिगणरूपं तु भिन्नमस्ति किल किं आ, तदेव वदन्नस्मि भवति भावयति इति अस्ति। तदेव वदन्नस्मि अस्तु। चुरादिषु बहुभ्यः धातुभ्यः णिच् विकल्पेन भवति अतः स्वार्थनिजन्त रूपेण यथा रूपाणि भवन्ति तथा तु भवन्ति एव परन्तु णिचं विनापि तत्र रूपाणि भवन्ति सः विषयः ज्ञापकसिद्धः भवति तदर्थं केचन सिद्धान्ताः तत्र प्रतिपाद्यन्ते चुरादिषु तान् सिद्धान्तान् पुरस्कृत्य सर्वेषां धातूनां न भवति केचन एव धातवः सन्ति येषां विकल्पेन तत्र एवं णिच् भवति अतः तदर्थं विस्तरेण वयं चुरादिगणे पठिष्यामः कौमुदीकक्षायाम् अस्तु अस्तु तर्हि तत्र भवते भवेते भवन्ते इति भवति वा रूपाणि? आम् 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 अपि अस्तु स्वार्थनिच् अपि स्वीकर्तुं शक्यते अस्तु। भावयते सर्वं नाम प्राप्नोति हम्म, सर्वं यः सः शिवः सः भवः परन्तु तत्र तर्हि प्रक्रियायां भावि अच् भावि अ णिर्णिट् इत्यनेन अकारस्य लोपः करणीयः भविष्यति हा तत्र उपधा ह्रस्वः तु तर्हि चिन्तनीयः यतः णित् स्वीकृतं चेत् भावः इति रूपं भविष्यति सत्यं अतः सत्यं। भवते भवः इति साधनीयं चेत् णिचः अभावः एव स्वीकरणीयः अत्र यस्मिन् पक्षे णिच् न भवति तस्मिन् पक्षे भवः इति रूपम् एवमपि सिद्ध्यति इति अ, ग्रन्थकारस्य वा इति कृत्वा मतान्तरम् अन्यथा भवति इत्यनेन तु भवः सिद्ध्यति एव खलु क्लेशः नास्ति आम् सत्यम्। अस्तु अग्रे अत्र खण्डनादिविषयः अस्ति अग्रे गच्छामः अपि च तत्र पचादिगणः आकृतिगणः इति आम् कारणात् सर्वत्र तस्य उपयोगं कृत्वा अच् लक्ष्यानुरोधेन लक्षानुरोधः। सत्यं सत्यं। अग्रे अस्ति भीमः सः शिवः भीमः अपि अस्ति तत्र यद्यपि हम्म, हम्म, पञ्चसु पाण्डवेषु अपि अन्यतमः भीमः द्वयोः अपि एषा व्युत्पत्तिः सङ्गता भवति शिवस्य कृते अपि पाण्डवभीमस्य कृते अपि बिभेत्यस्मात् यस्मात् भीतिः जायते ह? तादृशः अस्ति सः यदा अ, तत्र वरयात्रां स्वीकृत्य आगतः ह? पार्वतीगृहं प्रति तस्याः श्वश्रूः का सा मैना इति वदन्ति किं नाम तस्याः विस्मरम् मैनाकः। हा शिवस्य श्वश्रूः सा तु आम् मूर्छां प्राप्य घण्टाद्वयं घण्टात्रयं यावत् आम् महोदय। चेतना एव न आगता एषः कः भोः कीदृशः पुनः अन्ये तु तस्य वरयात्रायाम् अन्यविधान् तत्र दृष्ट्वा तस्य गणान् दृष्ट्वा तु ओहो हो एतत् सर्पः तत्र हा, भस्मः दृष्ट्वा तस्य भस्म मूर्छा जाता। हा, परन्तु अन्यविधः तस्य गणः आसन् अरे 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 किं जातं तर्हि मैना पार्वती माता तु मूर्छामेव प्राप्तवती एवं रीत्या रुचिकराः प्रसङ्गाः वर्तन्ते अत्र अस्माकं नार्त् इण्डिया मध्ये अत्यन्तं लोकभाषायां पञ्जाबी पहाडी इत्यादिषु शिवविवाहस्य गीतानि निर्मितानि भवन्ति तानि यदि शृणुमः एकवारं तदा एवं भासते अरे कालिदासः तु अधुनापि लोके अस्ति संस्कृतेन नास्ति स भिन्नः विषयः एवमेव यदि भवन्तः दक्षिणस्य लोकगीतानि शृण्वन्ति कदाचित् एवं भासते अरे कालिदासस्य रसः कुत्र एतेषां पुरतः कथं नाम आन्ध्र तेलुगु भाषायां कन्नडे वा नार्त् मध्ये वा तथा ते नाम एतेन ज्ञायते यत् कवित्वपरम्परा अपि अस्यां सृष्टौ सृष्टि उत्पत्तिकालादेव वर्तते
यद्यपि संस्कृतकवित्वं पूर्वम् अङ्गीकुर्मः, परन्तु तथा पुराणकारेण वसुलोकेऽपि संस्कृतात् प्रविष्टम् अङ्गीकुर्मः, पुराणकारेण तथा कथं रुचिकरी कथा निर्मिता, ततः लोके अद्यावधि तेषां तत्र चरित्राणि सङ्कीर्त्यन्ते। अस्तु, तर्हि महो यस्मात् महोदय, दक्ष प्रजापतिः अस्ति, सत्याः पिता। सत्याः गृहं गतः सः विवाह हाँ, वरयात्रं स्वीकृत्य, दक्ष प्रजापति अथवा प्रसु। पार्वत्याः गृहं। तर्हि पार्वत्याः किं स्टोरी अस्ति? पार्वत्याः पिता कः, तस्याः माता का? औ, पार्वती। पार्वती तु हाँ। पश्चात् अस्ति खलु। पार्वती तु, यद्यपि पार्वती एव सत्याः अवतारम् अथवा सा एव शक्तिः सा इति वदन्ति, तथापि पार्वत्याः अपि एकम् ऐतिह्यं। यतः इदानीं चित्रेषु या दृश्यते सा तु पार्वती दृश्यते। तस्य अङ्के गणपतिः भवति, पार्श्वे कार्तिकेयः भवति शिवेन सह। यतः सती तु यागे दिवङ्गतिं प्राप्तवती खलु। अतः पार्वत्याः अपि ऐतिह्यम् अस्ति। सत्यं सत्यं। अतः सा कुत्र जन्म प्राप्तवती, कस्याः कन्या इति अधुना न स्मरामि, पश्चात् सूचयन्तु यदि भवन्तः स्मरन्ति। अस्तु, ततः एषः भीमः अस्ति। सूत्रमस्ति उणादिसूत्रं, न न पाणिनिसूत्रमस्ति भीमादयोपादाने, नाम अपादाने भीमादयः शब्दाः निपात्यन्ते। उणादिसूत्रेण मक् प्रत्ययान्तः भीमशब्दः सिद्ध्यति। भी धातुः अस्ति, भियः शुक् वा, भी धातोः मक् प्रत्ययः भवति, तस्य शुक् विकल्पेन भवति। शुक् आगमः यस्मिन् पक्षे भवति तस्मिन् पक्षे तु भीष्म इति रूपं सिद्धं भवति, यस्मिन् पक्षे शुक् आगमः न भवति तस्मिन् पक्षे भीम इति रूपं सिद्धं भवति। मकः कित्वात् धातुः गुणः न भवति इति च विशेषः। समीचीनम्। ततः स्थाणुः इति साध्यते। तिष्ठति यः सः स्थाणुः, सः सर्वत्र तिष्ठति। कैलासे तु तिष्ठति एव, परन्तु तत्रैव तिष्ठति, अन्यत्र न तिष्ठति इति नास्ति। यतः पौराणिकी कल्पना तु एका, तत्र तस्य महिमानम् अवगन्तुं कथामाध्यमेन, रुचिकर कथामाध्यमेन तस्य महिमानम् अवगन्तुं पुराणे तस्य स्वरूपं कल्पितम् अस्ति। वस्तुतः शिवस्य रूपं नास्ति किमपि। सः तु निराकारः सन्, सर्वेषु आकारेषु विद्यमानः च सन्, सर्वत्र व्यापकः अस्ति। अतः सः सर्वत्र तिष्ठति। अतः स्था धातोः णुप्रत्ययः स्थाणुः इति सूत्रेण निपात्यते। स्थाणुः इति रूपं सिद्धमत्र भवति शिवार्थे। अग्रिमः शब्दः अस्ति श्लोके रुद्रः। रोदयति दुष्टान्, यदि दुष्टान् अत्र नास्ति इति लिखितं, परन्तु दुष्टान् एव रोदयेत् खलु। उत्तमाः सज्जनाः तस्य भक्ताः ये सन्ति, तान् तु किमर्थं रोदयेत् सः, तथा तु न करोति खलु। अतः भक्तान् सः न, दुष्टान् सः रोदयति। तर्हि रुद् धातुः, रुधिर अश्रुविमोचने इति अर्थे यः धातुः, तस्मात् धातुः अणिच् प्रत्ययः भवति, प्रेरणार्थकः, हेतुमति च। ततः उणादिसूत्रमेकम् अस्ति, रोदेर्णिलुक् च। रुद् धातोः उणादिः रक् प्रत्ययः भवति, णेः लुक् च भवति। धातोः गुणः भवति लघुपदगुणः, पुगन्तलघुपदस्य च। अतः रोदि र णि लोपः, रोद र, हा, निमित्तापाय नैमित्तिकस्याप्यपायः। णिचं निमित्तीकृत्य पुगन्तलघुपदगुणः जायते, एवं खलु। णिचेव नास्ति तर्हि लघुपदगुणः अपि कुतः न भवति खलु। अतः रुद् धातोः रेफोत्तरवर्ती उकारः तथैव तिष्ठति। णि लुक्, णेः लुक् उक्तम्, अवधानं कुर्वन्तु। यद्यपि लुप्तं णिचं प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणव्यवस्थाम् आश्रित्य रुद् इति यद् अङ्गम्, यस्मात् प्रत्ययः विधीयते तदङ्गम्, रुद् इति यद् अङ्गम्, तस्य णिचः अदर्शने सत्यपि गुणः प्राप्तः भवति पुगन्तलघुपदस्य च, परन्तु न लुमताङ्गस्य इति अस्ति काचित् व्यवस्था।
लुमता लुप्ते सति अङ्गकार्यं न भवति। तर्हि अत्र णेः लुमता लोपः कृतः अस्ति, लुमान्कः लुक्, लुमता लोपः कृतः अस्ति इति कारणतः लघुपदगुणः अङ्गकार्यं यदस्ति लघुपदगुणः तन्न भवति इति भावः। अतः रेफोत्तरवर्ति उकारः तथैव तिष्ठति, रुद्र रुद्र रुद्रः इति रूपं सिद्धं भवति। समीचीनम्। अन्तिमं नाम भवति उमापतिः। एषा उमा उमा पार्वत्याः एव नामान्तरं भवति खलु। तर्हि तत्र अ, उमायाः पतिः समाप्तं, षष्ठी तत्पुरुषसमासः भवति। उमा इति दुर्गायाः अपि नाम भवति, यत् दुर्गा अपि तस्याः एव एकः भेदविशेषः उच्यते खलु। मूलतः सती एव, सती अपि का अस्ति, सती शिवस्य शक्तिः अस्ति, अभेदः अस्ति तत्र। तत् कल्पनादृष्ट्या एव तत्र, कथादृष्ट्या एव तत्र पतिपत्नीत्वम् इति सांसारिकः सम्बन्धः दर्श्यते तयोः। वस्तुतः भेदः नास्ति तत्र। या एषा यूनिवर्सल् पावर् अस्ति खलु, शक्तिः, यदा वयं पावर् नाम सर्वत्र विराजमाना या शक्तिः, यदा स्त्रीलिङ्गे वदामः तदा सा शक्तिः इत्युच्यते, पुल्लिङ्गे वदामः तदा सः ईश्वरः इत्युच्यते, नपुंसकलिङ्गे वदामः चेत् सः तद् ब्रह्म इत्युच्यते। वस्तुतः पश्यामः, यदि अस्माकम् अवगमनार्थं पर्यायशब्दाः अस्माभिः कल्पिताः, तस्य लिङ्गानि च अस्माभिः कल्पितानि, वस्तुतः लिङ्गं तत्र नान्वेति, सः सर्वलिङ्गी अस्ति, एकस्मिन् पर्टिक्युलर् लिङ्गे एव सः अस्ति इति नास्ति, सः तु सर्वत्र विद्यमानः वर्तते। अस्तु, हा तर्हि अ, उमा तत्र शब्दः यः वर्तते, माति इति उमा एवमपि विभक्तिः व्युत्पत्तिः श्रूयते। उ अर्थात् शिव, माति मिमीते वा, मा माने एतादृशानां शिवम् अङ्गीकरोति, तस्य मानं सम्माननं करोति इति या सा उमा। अन्याः अपि व्युत्पत्तयः सन्ति, अग्रे आगच्छेत् उमा शब्दः तदा इतोपि व्युत्पत्तिः द्रक्ष्यामः। कोशान्तराणि अपि भवन्तः द्रष्टुं शक्नुवन्ति। पादः तु डति प्रत्यये, पतिशब्दः तु बहुवारम् अस्माभिः चर्चितः, षष्ठी तत्पुरुषसमासश्च अत्र उमापतिः इति प्रयोगः सिद्धः भवति इति। अष्टचत्वारिंशत् नामानि शम्भोः अस्माभिः संकीर्तितानि, पठितानि, व्युत्पत्तिसहितानि अत्र विचारितानि। भगवान् शम्भुः सर्वेषु कृपां कुर्यात्, अनुग्रहं कुर्यात्। सर्वे भवन्तु सुखिनः इति यत् उद्घोषं वयं कुर्मः, तद् उद्घोषं वस्तुतः धरायां सर्वत्र तत्र वास्तविकतां गृह्णीयात् इति आशास्य अद्यतनपाठमत्र उपसंहरेम। यदि कोऽपि प्रश्नः अस्ति तर्हि कृपया उपस्थाप्यताम्। अस्तु, तर्हि मङ्गलाचरणं कुर्मः। एकः प्रश्नः अस्ति महोदय, आं पृच्छामि वदतु। वा? आं वदतु। गङ्गाधरः इति अस्ति, किन्तु आम्। गङ्गा शिवस्य पत्नी इति किमपि प्रमाणम् अस्ति वा? तदर्थं तु इदानीं पुराणज्ञाः कुत्रापि पुराणेषु सर्वत्र हास्यार्थं वदन्ति जनाः पत्नीद्वयम् इति, किन्तु एवं प्रमाणम् अस्ति वा? केवलं धरति इत्येव वा इति? मृग्यं पत्नी अस्ति वा न वा इति तु द्रष्टव्यम्। अस्तु, धन्यवादः। एकक्षणं, तत्र कल्पद्रुमस्य विवेचनं पश्यामः। क्षणमे, अत्र कल्पद्रुमे भवति इतिहासः अपि भवति। अत्र कल्पद्रुमकारः किं करोति अथवा वाचस्पत्यकारः किं करोति, तत्र सोदाहरणम् उद्धरणसहितं तत्र विवरणं प्रस्तौति। पश्यन्तु, गमयति, प्रापयति, ज्ञापयति, शक्तिः। पश्यन्तु, विष्णुपदी जह्नुतरे सुरनिमग्ना भागीरथी विष्णु इत्यादि इत्यादि। पश्यन्तु, कति पर्यायशब्दाः, 48 सन्ति।
अस्या जलस्य गुणः स्वादुत्तम अस्तु अस्तु इत्यादि इत्यादि। हिमवत्प्रभवः हिमवशीतलः हिमालयः। हाँ, अत्र किञ्चिदस्ति। पृथिव्याम् अस्याः अवतरणकालः सुतान् भगीरथ पृथिव्यां गङ्गानयनाय तपस्तेपे ततो ब्रह्मा तुष्टिं वरं दत्त्वा गङ्गाधारणार्थं शिवाराधनं कर्तुम् उक्तवान्। सः शिवं पर्यतोषयत्। शिवः तुष्टिं प्राप्तवान्। शिवोऽपि हिमालयपर्वतं गत्वा जटाः विकीर्य पत इति गङ्गाम् अब्रवीत्, नाम त्वं पतनं कुरु। तदा सा तज्जटासु पतित्वा संवत्सरपर्यन्तं बभ्राम। ततो शिवो भागीरथपदार्थाय जटामेव अस्तु अस्तु पृथ्वीभागे पञ्चाशत् रसादनम् एवं पुराणेषु क्वचित् विवरणं लब्धुं शक्यते। विस्तृतम् अस्ति अत्र पठनीयमेकं, परन्तु अहम् अत्र एकां दृष्टिम् इतोपि स्थापयामि। इदानीं लौकिकः यथा पतिपत्नीसम्बन्धः पार्वत्या साकं कल्पितः पुराणेषु अथवा अन्यत्र अन्यत्र शिवस्य, तथा गङ्गा साकमपि अस्ति इति द्रष्टव्यम्। अहं न जानामि अस्मिन् विषये, पुराणज्ञः प्रष्टव्यः। अपि च एकः अन्यः विषयः, पतिशब्दः केवलं अ, यः सप्तपदीं कृत्वा कयाचित् महिलया साकं। महोदय। हाँ जी, श्रूयते वा? हाँ, अधुना श्रूयते महोदय, हाँ, मध्ये स्तः। हाँ। कयाचित् महिलया साकं गार्हस्थजीवनं करोति, सः एव पतिः इति न। पतिशब्दः रक्षकः इत्यर्थे अपि भवति। यथा अयोध्यापति श्रीरामः, कृष्णस्य 16,000 ऊर्ध्वं पत्न्यः आसन्, सः तेषां पतिः आसीत्। तर्हि तस्य अयं नार्थः यत् सः सर्वाभिः सह अपि गार्हस्थ्यधर्मं निर्वहति स्म। जरासन्धः दैत्यकल्पाः दुष्टाः आसन्, बहु अत्याचारिणः आसन्। तेषां पाशे पतिताः महिलाः क्वचित् गत्वा आयान्ति चेत् समाजः सरलतया नाङ्गीकरोति, परन्तु कृष्णस्य तथा सामर्थ्यम् आसीत्। सः तासां रक्षकः जातः, अतः पतिः नाम रक्षकः इति। अतः शिवः स, परमात्मा, सः गङ्गायाः अपि रक्षणं कृतवान्, धारणं कृतवान्, तथा अनवरतरूपेण पृथिव्यां प्रवाहं तस्याः कृतवान्। आ, यथा पार्वत्या सह पत्नीसम्बन्धः तत्तु द्रष्टव्यं महोदय, अहं न जानामि अस्मिन् विषये। पुराणज्ञाः द्रष्टव्य अथवा पठित्वा कदाचित् ज्ञातुं शक्येत, परन्तु विस्तृतं विवरणमिदम्। अत्र मम एतावती एव मतिः। अस्तु, धन्यवादः धन्यवादः। हा, मङ्गलाचरणं कुर्मः तर्हि। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणा सेव्यतामक्षयो धीरा सश्रिये चामृताय च। एवञ्च मान्यः, अमरकोशः इत्याख्यस्य ग्रन्थस्य तत्र स्वर्गवर्गस्य 33 एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनरुपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः, श्रोतृभ्यः।